प्रणमे श्री सादेवं गौरीपुत्रं विनायकं भक्तावासमस्मि नित्यं आयुकामार्थ सिद्धे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्धम्यः पठेनर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लब्धे विद्यां धनार्थी लब्धे धनं पुत्रार्थी लब्धे पुत्रान् मोक्षार्थे लब्धे गतिं जपे ज्ञानमपतये स्तोत्रं षड्भिर्मासे फलं लभे संवत्सरे न सिद्धिं च लब्धे नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णं। प्रणमे श्री सादेवं गौरीपुत्रं विनायकं भक्तावासमस्मि नित्यं आयुकामार्थ सिद्धे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्धम्यः पठेनर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लब्धे विद्यां धनार्थी लब्धे धनं पुत्रार्थी लब्धे पुत्रान् मोक्षार्थी लब्धे गतिं जपे ज्ञानमपतये स्तोत्रं षड्भिर्मासे फलं लभे संवत्सरे न सिद्धिं च लब्धे नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम्। प्रणमे श्री सादेवं गौरीपुत्रं विनायकं भक्तावासमस्मि नित्यं आयुकामार्थ सिद्धे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्धम्यः पठेनर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लब्धे विद्यां धनार्थी लब्धे धनं पुत्रार्थी लब्धे पुत्रान् मोक्षार्थी लब्धे गतिं जपे ज्ञानमपतये स्तोत्रं षड्भिर्मासे फलं लभे संवत्सरे न सिद्धिं च लब्धे नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णं। प्रणमे श्री सादेवं गौरीपुत्रं विनायकं भक्तावासमस्मि नित्यं आयुकामार्थ सिद्धे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्धम्यः पठेनर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लब्धे विद्यां धनार्थी लब्धे धनं पुत्रार्थी लब्धे पुत्रान् मोक्षार्थी लब्धे गतिं जपे ज्ञानमपतये स्तोत्रं षड्भिर्मासे फलं लभे संवत्सरे न सिद्धिं च लब्धे नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम्। प्रणमे श्री सादेवं गौरीपुत्रं विनायकं भक्तावासमस्मि नित्यं आयुकामार्थ सिद्धे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्धम्यः पठेनर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लब्धे विद्यां धनार्थी लब्धे धनं पुत्रार्थी लब्धे पुत्रान् मोक्षार्थी लब्धे गतिं जपे ज्ञानमपतये स्तोत्रं षड्भिर्मासे फलं लभे संवत्सरे न सिद्धिं च लब्धे नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम्। प्रणमे श्री सादेवं गौरीपुत्रं विनायकं भक्तावासमस्मि नित्यं आयुकामार्थ सिद्धे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्धम्यः पठेनर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लब्धे विद्यां धनार्थी लब्धे धनं पुत्रार्थी लब्धे पुत्रान् मोक्षार्थी लब्धे गतिं जपे ज्ञानमपतये स्तोत्रं षड्भिर्मासे फलं लभे संवत्सरे न सिद्धिं च लब्धे नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम्।
प्रणमे श्री सादेवम गौरीपुत्रम विनायकम भक्तावासमस्मिरे नित्यम आयुकाम अर्थ सिद्धे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्धं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् धन्मपतये स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरे निसिद्धिं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे सङ्कटनाशन गणेश स्तोत्रं सम्पूर्णम्। प्रणमे श्री सादेवं गौरीपुत्रं विनायकं भक्तावासमस्मिरे नित्यम् आयुकामार्थ सिद्धे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्धं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् धन्मपतये स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरे निसिद्धिं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे सङ्कटनाशन गणेश स्तोत्रं सम्पूर्णम्। प्रणमे श्री सादेवं गौरीपुत्रं विनायकं भक्तावासमस्मिरे नित्यम् आयुकामार्थ सिद्धे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्धं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् धन्मपतये स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरे निसिद्धिं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे सङ्कटनाशन गणेश स्तोत्रं सम्पूर्णम्। प्रणमे श्री सादेवं गौरीपुत्रं विनायकं भक्तावासमस्मिरे नित्यमायुकामार्थ सिद्धे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्धं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् धन्मपतये स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरे निसिद्धिं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे सङ्कटनाशन गणेश स्तोत्रं सम्पूर्णम्। प्रणमे श्री सादेवं गौरीपुत्रं विनायकं भक्तावासमस्मिरे नित्यम् आयुकामार्थ सिद्धे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्धं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् धन्मपतये स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरे निसिद्धिं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे सङ्कटनाशन गणेश स्तोत्रं सम्पूर्णम्।